अथातस्त्रिशोऽथीयमध्यायं व्याख्यास्यामः। इति हस्माः भगवानात्रेयः। त्रयश्चोथा भवन्ति वातपित्तश्लेष्मनिमित्ताः। ते पुनर्द्विविधानि जागन्तु भेदेन। तत्रागन्तवश्छेदनभेदनक्षणनभञ्जनपिच्छनोत्पेषणप्रहारवधबन्धनवेष्टनव्यधनपीडनादिभिर्वा भल्लातकपुष्पफलरसात्मगुप्ताशूकक्रिमिशूकाहितपत्रलतागुल्मसंस्पर्शनैर्वा स्वेदनपरिसर्पणावमूत्रणैर्वा विषिणां सविषप्राणिदंष्ट्रादन्तविषाणनखनिपातैर्वा सागरविषवातहिमदहनसंस्पर्शनैर्वा शोथाः समुपजायन्ते। ते पुनर्यथास्वं हेतुव्यञ्जनैरादावुपलभ्यन्ते निजव्यञ्जनैकदेशविपरीतैः। बन्धमन्त्रागतप्रलेपप्रतापनिर्वापणादिभिश्चोपक्रमैरुपक्रम्यमाणाः प्रशान्तिमापद्यन्ते। निजाः पुनः स्नेहस्वेदवमनविरेचनास्थापनानुवासनशिरोविरेचनानामयथावत्प्रयोगान् मिथ्यासंसर्जनाद्वाक् स्थर्ग्यलसकविसूचिकाश्वासकासातिसारशोषपाण्डुरोगोदरज्वरप्रदर भगन्धरार्शोविकारातिकर्षणैर्वा कुष्ठकण्डूपिडकादिभिर्वा छर्दिक्षवधूद्गारशुक्रवातमूत्रपुरीशवेगधारणैर्वा कर्मरोगोपवासाध्वकर्षितस्य वा सहसातिगुर्वं ललवणपिष्टान्नफलशाकरागदधिहरितकमध्यमन्दकविरूढनवशूकसमीधान्यानूपौदकपिशितोपयोगान् मृत्पङ्कलोष्टभक्षणाल्लवणातिभक्षणात् गर्भसम्पीडनादामगर्भप्रपतनात् प्रजातानां च मिथ्योपचारादुदीर्णदोषत्वाच्च शोभाः प्रादुर्भवन्ति। इत्युक्तः सामान्यो हेतुः। अयं त्वत्र विशेषः शीतरूक्षलघुविशदश्रमोपवासातिकर्षणक्षपणादिभिर्वायुः प्रकुपितस्त्वं मांसशोणितादीन्यभिभूय शोभं जनयति। स क्षिप्रोत्थानप्रशमो भवति। तथा श्यामारुणवर्णः प्रकृतिवर्णो वा चलस्पन्दनः खरपरुषभिन्नत्वग्रोमा छिद्यत इव भिद्यत इव पीड्यत इव सूचीभिरिव तुद्यते पिपीलिकाभिरिव संसृप्यते सर्षपकल्कावलिप्त इव चिमिचिमायते संकुच्यत आयम्यत इवेति वातशोथः उष्णतीक्ष्णकटुकक्षारलवणाम्लाजीर्णभोजनैरज्ञातपप्रतापैश्च पित्तं प्रकुपितं त्वं मांसशोणितान्यभिभूय शोथं जनयति। स क्षिप्रोत्थानप्रशमो भवति। कृष्णपीतनीलताम्रावभास उष्णो मृदुः कपिलताम्ररोमा पुष्यते दूयते धूप्यते ऊष्मायते स्विद्यते क्लिद्यते न च स्पर्शमुष्णं च सुषूयत इति पित्तशोथः। गुरुमधुरशीतस्निग्धैरतिस्वप्नाव्यायामादिभिश्च श्लेष्मा प्रकुपितस्त्वं मांसशोणितादीन्यभिभूय शोथं जनयति। स कृच्छ्रोत्थानप्रशमो भवति। पाण्डुश्वेतावभासो गुरुस्निग्धश्लक्ष्णस्थिरस्त्यानः शुक्लाग्ररोमा स्पर्शोष्णसहश्चेति श्लेष्मशोथः। यथा स्वकारणाकृतिसंसर्गाद्विदोषजास्त्रयश्चोथा भवन्ति। यथा स्वकारणाकृतिसन्निपातात् सान्निपातिक एकः। एवं सप्तविधो भेदः।
प्रकृतिभिस्ताभिस्ताभिर्भिद्यमानो द्विविधस्त्रिविधश्चतुर्विधः सप्तविधोऽष्टविधश्च शोथ उपलभ्यते पुनश्चैक एवोच्चेधसामान्यात् भवन्ति चात्र श्रूयन्ते यस्य गात्राणि स्वपन्ति वरुजन्ति च पीडितान्युन्नमन्त्याशु वातशोथं तमादिशेत् यश्चाप्यरुणवर्णाभः शोथो नक्तं प्रणश्यति स्नेहोष्णमर्दनाभ्यां च प्रणश्येत् स च वातिकः यः पिपासाज्वरार्तस्य दूयतेऽथ विदह्यते स्विद्यति क्लिद्यते गन्धी सपैत्तस्वयथुस्मृतः यः पीतनेत्रवक्त्रत्वक् पूर्वं मध्यात् प्रशूयते तनुत्वक्चातिसारी च पित्तशोथः स उच्यते शीतः सक्तगतिर्यस्तु कण्डूमान् पाण्डुरेव च निपीडितो नोन्नमतिष्वयथुः स कफात्मकः यस्य शस्त्रकुशच्छिन्नाच्छोणितं न प्रवर्तते कृच्छ्रेण पिच्छास्रवतिः स चापि कफसम्भवः निदानाकृतिसंसर्गाच्छ्वयथुः स्याद्विदोषजः सर्वाकृतिः सन्निपाताच्छोथो व्यामिश्रहेतुजः यस्तु पादाभिनिर्वृत्तः शोथः सर्वाङ्गगो भवेत् जन्तोः स च सुकष्टः स्यात् प्रसृतः स्त्रीमुखाच्च यः यश्चापि गुह्यप्रभवः स्त्रिया वा पुरुषस्य वा स च कष्टतमो ज्ञेयो यस्य च स्युरुपद्रवाः छर्दिश्वासो रुचिस्तृष्णा ज्वरोऽतिसार एव च सप्तकोऽयं स दौर्बल्यः शोफोपद्रवसङ्ग्रहः यस्य श्लेष्मा प्रकुपितो जिह्वामूलेव तिष्ठते आशु सञ्जनयेच्छोथं जायते स्योपजिह्विकात् यस्य श्लेष्मा प्रकुपितः काकले व्यवतिष्ठते आशु सञ्जनयेच्छोफं करोति गलशुण्डिकाम् यस्य श्लेष्मा प्रकुपितो गलबाह्येव तिष्ठते शनैः सञ्जनयेच्छोफं गलगण्डोऽस्य जायते यस्य श्लेष्मा प्रकुपितस्तिष्ठत्यन्तर्गले स्थिरः आशु सञ्जनयेच्छोफं जायते स्य गलग्रहः यस्य पित्तं प्रकुपितं स रक्तं त्वचि सर्पति शोफं सरागं जनयेद्विसर्पस्तस्य जायते यस्य पित्तं प्रकुपितं त्वचि रक्तेव तिष्ठते शोथं सरागं जनयेत्पीडका तस्य जायते यस्य प्रकुपितं पित्तं शोणितं प्राप्य शुष्यति तिलकापिप्लवो व्यङ्गा नीलिका तस्य जायते यस्य पित्तं प्रकुपितं शङ्खयोरवतिष्ठते श्वयथुः शङ्खको नाम दारुणस्तस्य जायते यस्य पित्तं प्रकुपितं कर्णमूलेव तिष्ठते ज्वरान्ते दुर्जयोऽन्ताय शोथस्तस्योपजायते वातः प्लीहानमुद्धूय कुपितो यस्य तिष्ठति शनैः परितुदन् पार्श्वं प्लीहा तस्याभिवर्धते यस्य वायुः प्रकुपितो गुल्मस्थानेव तिष्ठते शोफं सशूलं जनयन् गुल्मस्तस्योपजायते यस्य वायुः प्रकुपितः शोफशूलकरश्चरन् वंशनाद्वृषणौ याति वृद्धिस्तस्योपजायते यस्य वातः प्रकुपितस्त्वं मांसान्तरमाश्रितः शोथं सञ्जनयेत् कुक्षाबुदरं तस्य जायते
यस्य वातः प्रकुपितः कुक्षिमाश्रित्य तिष्ठति नाधो व्रजति नाप्यूर्ध्वमानाहस्तस्य जायते रोगाश्चोत्सेधसामान्यदधिमांसार्बुदादयः विशिष्टानामरूपाभ्यां निर्देश्याशोथसङ्ग्रहे वातपित्तकफायस्य युगपत्कुपितास्त्रयः जिह्वामूलेव तिष्ठन्ते विदहन्तः समुच्छ्रिताः जनयन्ति भृशं शोथं वेदनाश्च पृथग्विधाः तं शीघ्रकारिणं रोगं रोहिणीति विनिर्दिशेत् त्रिरात्रं परमं तस्य जन्तोर्भवति जीवितम् कुशलेन त्वनुक्रान्तः क्षिप्रं सम्पद्यते सुखी सन्ति ह्येवं विधा रोगाः साध्या दारुणसम्मताः ये हन्युरनुपक्रान्ता मिथ्याचारेण वा पुनः साध्याश्चाप्यपरे सन्ति व्याधयो मृदुसम्मताः यत्नायत्नकृतं येषु कर्म सिद्ध्यत्यसंशयम् असाध्याश्चापरे सन्ति व्याधयो याप्यसंज्ञिताः सुसाध्वपि कृतं येषु कर्म यात्राकरं भवेत् सन्ति चाप्यपरे रोगा येषु कर्म न सिद्ध्यति अपि यत्नकृतं बालैर्न तान् विद्वानुपाचरेत् साध्याश्चैवाप्यसाध्याश्च व्याधयो स्मृताः मृदुदारुणभेदेन ते भवन्ति चतुर्विधाः त एवापरिसङ्ख्येया भिद्यमाना भवन्ति हि रुजावर्णसमुत्थानस्थानसंस्थाननामभिः व्यवस्थाकरणं तेषां यथा स्थूलेषु सङ्ग्रहः तथा प्रकृतिसामान्यं विकारेषूपदिश्यते विकारनामा कुशलो न जिह्रीयात् कदाचन न हि सर्वविकाराणां नामतोऽस्ति ध्रुवा स्थितिः स एव कुपितो दोषः समुत्थानविशेषतः स्थानान्तरगतश्चैव जनयत्यामयान् बहून् तस्माद्विकारप्रकृतिरधिष्ठानान्तराणि च समुत्थानविशेषांश्च बुद्ध्वा कर्म समाचरेत् यो ह्येतत्त्रितयं ज्ञात्वा कर्माण्यारभतेऽभिषक् ज्ञानपूर्वं यथा न्यायं स कर्मसु न मुह्यति नित्याः प्राणभृतां देहे वातपित्तकफास्त्रयः विकृताः प्रकृतिस्था तान् बुभुच्छेत पण्डितः उत्साहोच्छ्वासनिश्वासचेष्टा धातुगतिः समा समो मोक्षो गतिमतां वायोः कर्मा विकारजम् दर्शनं पक्तिरूष्मा चक्षुतृष्णा देहमार्दवम् प्रभा प्रसादो मेधा च पित्तकर्मा विकारजम् स्नेहो बन्धस्थिरत्वं च गौरवं वृषताबलम् क्षमा धृतिरलोभश्च कफकर्मा विकारजम् वाते पित्ते कफे चैव क्षीणे लक्षणमुच्यते कर्मणः प्राकृतार्थानिर्वृद्धिर्वापि विरोधिनाम् दोषप्रकृतिवैशेष्यं नियतं वृद्धिलक्षणम् दोषाणां प्रकृतिर्हानिर्वृद्धिश्चैवं परीक्ष्यते तत्र श्लोकाः संख्यां निमित्तं रूपाणि शोधानां साध्यतां न च तेषां विकाराणां शोधा
पूर्वजान् विधिभेदं विकाराणां त्रिविधं बोध्य संग्रहम् प्राकृतं कर्म दोषाणां लक्षणं हानिवृद्धिषु वीतमोहरजो दोषलोभमानमदस्पृहः व्याख्यातवांस्त्रिशोथीये रोगाध्याये पुनर्वसुः इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने त्रिशोथीयो नामाष्टादशोऽध्यायः।